ॐ श्री सूर्यदेवाय नमः श्री आदित्यद्वादशनामस्तोत्रम् आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पञ्चमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः तमम् हरिदशवचा अष्टमम् तु विभावसुहु नवमम् दिनकृत प्रोक्तम् दशमम् द्वादशात्मकः येकादशम् त्रयी मूर्ति द्वादशम् सूर्येव वचा द्वादशात् इत्यनामानि प्रातकाले नश्यते तस्य सर्व दुः कम् च नश्यति दद्रुकुष्ठहरम् चैव दारिद्र्यम् हरते ध्रुवम् सर्वतीर्थकरम् चैव सर्वकामफलप्रथम् यः पतेत्प्रातरुत्ताया भक्त्या स्तोत्रमिदं नरः सौख्यमायुस्तदारोग्यं लभते मोक्षमेव च इति श्री आदित्यद्वादशनामस्तोत्रम् सम्पूर्णम् ॐ देवाय नमः